तर्कभाषा कक्षां प्रति सर्वेषां हार्दं स्वागतम्। अतो मङ्गलश्लोकं वदामः। बालोऽपि यो न्यायनये प्रवेशम् अल्पेन वाञ्छत्य रसश्रुतेन संक्षिप्य युक्त्यन्विततर्कभाषा प्रकाश्यते तस्य कृते मयैषा। पूर्वतन कक्षासु वयं यदि आरम्भतः पश्यामः प्रमाणमिति विषयः उपस्थापयितुम् आरब्धः ग्रन्थकारेण। ततः प्रमाकरणं प्रमाणमिति उक्तम्। प्रमा नाम यथार्थज्ञानमित्यपि उक्तम्। कारणं साधकतमं नाम असाधारणं कारणमिति उक्तम्। ततः कारणं त्रिविधं समवायिकारणम् असमवायिकारणं निमित्तकारणमिति उक्तम्। ततः समवायः सम्बन्धः द्विधा इत्युक्तम्, संयोगः समवायश्च। ततः समवायः केषु भवति इति विचिन्त्य अवयव अवयविनोः गुणगुणिनोः क्रियाक्रियावतोः जातिव्यक्त्योः विशेषनित्यद्रव्ययोः इति समवायः उक्तः। ततः असमवायिकारणम् उक्तम्। तदनन्तरं द्रव्याणि, तत्र व्याख्याने विद्यमानाः केचन विषयाः अस्माभिः दृष्टाः। द्रव्याणि 9 भवन्ति, कर्माणि 5 भवन्ति, अभावः 4 इति एतावत्पर्यन्तम् अस्माभिः विषयाः ज्ञाताः सन्ति। ह्यः अयं विषयः अस्माभिः आरब्धः आसीत्, यत्तु अनधिगत अर्थगन्तृप्रमाणम् इति लक्षणं तन्न। अत्र पूर्वपक्षी आक्षिपति भवद्भिः उक्तं प्रमाणलक्षणं प्रमाकरणं प्रमाणमिति, तथा लक्षणं मास्तु अन्यत् लक्षणं वदामः प्रमाणस्य अनधिगत अर्थगन्त्र प्रमाणमिति। अनधिगतम्, अधिगतं नाम ज्ञातं, न अधिगतम् अनधिगतम्। अनधिगत अर्थगन्त्र प्रमाणमिति यत् अज्ञातम् अर्थं ज्ञापयति, अनधिगतम् अर्थं यत् ज्ञापयति गन्त्र गमयति, तत् प्रमाणम् इति लक्षणं वदामः इति पूर्वपक्षे आक्षिपति। सामान्यतः शास्त्रे एषा शैली भवति, यत् तु इति यदि वाक्यस्य आरम्भः भवति सः पूर्वपक्षः इति अस्माभिः अवगन्तव्यम्। यत् तु इति वाक्यम् आरभ्यते, ततः अग्रे तन्न इति भवति। अत्रापि वाक्ये यत् तु अनधिगत अर्थगन्त्रप्रमाणमिति लक्षणं तन्न नाम अत्र पूर्वपक्षः स्वीकृतः, अनन्तरं सिद्धान्तः उच्यते। अत्रापि सः वदति प्रमाणलक्षणम् एवं वदामः अनधिगत अर्थगन्त्रप्रमाणमिति। तदेव खलु भवद्भिरपि किमुक्तं प्रमाणस्य लक्षणं यथार्थज्ञानं ज्ञापयति, प्रमाकरणं प्रमाणमिति उक्तम्। अनधिगतम् अर्थं बोधयति, यद्वयं न जानीमः। अयं घटः इति ज्ञानम् अस्माकं नासीत्, घटं पश्यामः, अयं घटः इति ज्ञानं जायते, यथार्थज्ञानम्। अतः भवतां प्रमाणलक्षणं सङ्गच्छते खलु इति पूर्वपक्षी पृच्छति। तत्र सिद्धान्ती वदति, एकस्मिन्नेव घटे घटोऽयं घटोऽयमिति
धारावाहिकज्ञानानां गृहीतग्राहिणाम् अप्रामाण्यप्रसङ्गात् इति तत्र सिद्धान्ती वदति। एकः एव घटः यदा भवति एकस्मिन्नेव घटे घटोऽयमिति धारावाहिकज्ञानम् उत्पद्यते। कश्चन एकं घटं पश्यति, किञ्चित् कालानन्तरं पुनः तमेव घटं पश्यति। तदा पूर्वं तेन सः घटः दृष्टः अस्ति, अयं घटः इति ज्ञानमपि तस्य अस्ति। एवं स्थिति पुनः यदा तमेव घटं पश्यति, अयं घटः इति धारावाहिकं ज्ञानं तस्य भवति। तदा द्वितीयवारं यदा घटं पश्यति, अनधिगत अर्थः तेन न गृहीतः, अधिगतः एव अर्थः गृहीतः अस्ति। अतः प्रमाणम् इति भवतां लक्षणं तत्र न सङ्गच्छते। एकस्मिन्नेव घटे घटोऽयमिति धारावाहिकज्ञानानां गृहीतग्राहिणाम् अप्रामाण्यप्रसङ्गात्। द्वितीयक्षणे अपि तस्य अयं घटः इति ज्ञानं जायते, तज्ज्ञानं यथार्थज्ञानं। यदि भवतां लक्षणम् अङ्गीकुर्मः अनधिगत अर्थगन्त्र इति, द्वितीयक्षणे यज्ञानं जातम् अयं घटः इति इत्याकारकं ज्ञानं, तत्तु अनधिगत अर्थगन्त्र न, अधिगत अर्थगन्त्र एव। तर्हि द्वितीयक्षणे यज्ञानम् उत्पन्नम् अयं घटः इति, तस्य अप्रामाण्यप्रसङ्गात्, गृहीतग्राहिणाम् अप्रामाण्यप्रसङ्गात्। तत् प्रमाणमेव न इति दोषः स्यात्। तत् प्रमाणमेव, यथार्थज्ञानमेव, द्वितीयक्षणे उत्पन्नम् अयं घटः इति ज्ञानं प्रमाणमेव। अतः प्रमाणलक्षणं तत्र न स्यात् इति दोषः सिद्धान्तिना उक्तः। तदा पूर्वपक्षी पुनः पृच्छति, न च अन्य क्षणविशिष्टविषयीकरणात् अनधिगतार्थगन्त्रता अस्ति खलु इति पूर्वपक्षी पुनः पृच्छति। अन्यान्यक्षणविशिष्टविषयीकरणात् प्रथमक्षणे अयं घटः इति ज्ञानम् उत्पन्नं, पुनः सः घटं पश्यति, अन्यः क्षणः सः, तत्रापि अयं घटः इति ज्ञानम् उत्पन्नं। तेन तथा अन्यः क्षणः अस्ति, अन्यक्षणविशिष्टविषयीकरणात् प्रथमे क्षणे अयं घटः इति ज्ञानं जातं, द्वितीये क्षणे अयं घटः इति ज्ञानं जातम्। एवञ्च क्षणभेदः अस्ति, सः अन्यः क्षणः, एषः अन्यः क्षणः। तस्मिन् क्षणे अयं घटः इति ज्ञानम् उत्पन्नम्, अन्यस्मिन् क्षणे अयं घटः इति ज्ञानम् उत्पन्नम्। तर्हि भेदः तु अस्ति अन्यक्षणविशिष्टविषयीकरणात्। अन्यान्यक्षणेषु तादृशं विशिष्टं ज्ञानम् उत्पन्नम्, अयं घटः इति। तस्मिन् क्षणे तु तज्ज्ञानम् अनधिगतमेव। अतः अन्यक्षणविशिष्टविषयीकरणात् अनधिगत अर्थगन्त्रता अस्त्येव। अतः प्रमाणलक्षणं सङ्गच्छते खलु इति पूर्वपक्षी पुनः पृच्छति। तदा सिद्धान्ती वदति, प्रत्यक्षेण सूक्ष्मकालभेद अनाकलनात्। यद्यपि भवन्तः वदन्ति प्रथमक्षणः एवं ज्ञानं जातं, द्वितीयक्षणः इति, किन्तु यदा वयं प्रत्यक्षेण पश्यामः तदा सूक्ष्मः कालभेदः अस्माभिः अवगन्तुं न शक्यते। भवतां शास्त्रीयरीत्या प्रथमक्षणः द्वितीयक्षणः इति भवति, किन्तु यदा वयं प्रत्यक्षतः पश्यामः तादृशः सूक्ष्मकालभेदः अस्माभिः नावगम्यते। अतः द्वितीयक्षणेपि यः अयं घटः इति यज्ञानम् उत्पन्नं, तज्ज्ञानम् अप्रमाणं स्यादित्येव दोषः तिष्ठति, अनधिगतार्थः सः न भवति इति सिद्धान्ती वदति। पुनः सः विषयं योजयति, भेदग्रहे हि क्रियादिसंयोगान्तानां चतुर्णां योगपत्य अभिमानो न स्यात् इति एषः एतावत्पर्यन्तं ह्यः
ग्रहः नाम ज्ञानमित्यर्थः। भेदग्रहे हि क्रियादिसंयोगान्तानां चतुर्णां योगपद्य अभिमानो न स्यात्। अत्र एतस्य पुटस्य अधोभागे काचित् पङ्क्तिः दत्ता अस्ति, तत् पश्यामः। क्रिया क्रियातो विभागः, विभागात् पूर्वसंयोगनाशः, ततः उत्तरसंयोगोत्पत्तिः इति। अत्र उदाहरणम् एतैः अन्यत् स्वीकृतम्। वयम् अन्यत् उदाहरणं स्वीकुर्मः। किञ्चन कन्दुकमस्ति। कन्दुकं यदा वयं किञ्चित् मन्दं हस्तेन अग्रे प्रेषयामः, तावत्पर्यन्तं कन्दुकम् एकस्मिन् प्रदेशे आसीत्। कन्दुकस्य तस्य प्रदेशस्य संयोगः अपि आसीत्, भूतलस्य संयोगः आसीत्। यदा वयं हस्तेन मन्दं नुदामः तदा तस्मिन् कन्दुके क्रिया जाता। तदनन्तरं भूतले विद्यमानं कन्दुकं किञ्चित् अग्रे सोपानपर्यन्तं गतम्। यदा कन्दुकं सोपानपर्यन्तं गतं, क्रिया जाता। हस्तेन कन्दुकम् अस्माभिः अग्रे प्रेषितम्। कन्दुके क्रिया जाता। क्रियातः विभागः नाम कन्दुकं पूर्वं भूतले आसीत्। वयं यदा अग्रे प्रेषितवन्तः कन्दुकं, तद् भूतलात् अग्रे गतं, नाम भूतलस्य विभागः जातः, सोपानपर्यन्तं गत्वा स्थितम्। विभागात् पूर्वसंयोगनाशः, कन्दुकस्य भूतलस्य च संयोगः आसीत्, सः पूर्वसंयोगः, सः नष्टः। ततश्च उत्तरसंयोगोत्पत्तिः, इदानीं कन्दुकं सोपाने अस्ति। उत्तरसंयोगः नाम सोपानसंयोगः इदानीं जातः, उत्पत्तिः। इदानीं कन्दुकं सोपाने अस्ति, अतः सोपानस्य कन्दुकस्य च संयोगः अस्ति। एवम् आदौ क्रियातो विभागः, विभागात् पूर्वसंयोगनाशः, ततश्च उत्तरसंयोगोत्पत्तिः। एतत् सर्वं बहु वेगेन भवति। वयम् इदानीं शास्त्रीयरीत्या एवं विभागं कल्पयामः, किन्तु एतत् बहु वेगेन भवति इत्यतः युगपदेव एताः सर्वाः क्रियाः भवन्ति। अस्माभिः तस्य यदि तां क्रियां पश्यामः, एककाले एव सा सर्वापि क्रिया जाता इत्येव अस्माकम् अवगमनं भवति। एवं चतुर्विधः विभागः अस्माभिः तथा नावगम्यते। युगपदेव क्रिया जाता इति अस्माभिः दृश्यते। तदेव सः अत्र कथयति। भेदग्रहे हि, यदि वयम् एवं भेदं गृह्णीमः, अयं घटः इति पूर्वक्षणे अन्यः, द्वितीयक्षणे अन्यः घटः, द्वितीयक्षणे सः एव घटः अस्माभिः दृश्यते, अयं घटः इति अन्यज्ञानमिति यदि वयं भेदं गृह्णीमः, भेदग्रहे हि क्रियादिसंयोगान्तानां चतुर्णाम्। इदानीं यदुक्तं क्रियातो विभागः, विभागात् पूर्वसंयोगनाशः, ततश्च उत्तरसंयोगोत्पत्तिः इति क्रियादिसंयोग अन्तानां, क्रियातः आरभ्य संयोगपर्यन्तानां चतुर्णां योगपद्य अभिमानो न स्यात्। युगपत् इति अभिमानः न स्यात्। अतः अन्यान्यक्षणविशिष्टविषयीकरणात् अनधिगत अर्थगन्त्रता इति न वक्तव्यम्। अनधिगत अर्थगन्त्रप्रमाणम् इत्यपि लक्षणं न वक्तव्यम्। प्रमाकरणं प्रमाणम् इत्येव युक्तं लक्षणम् इति सिद्धान्तः अत्र कृतः। लक्षणम् अङ्गीकरणीयम्। प्रमाकरणं प्रमाणम् इत्येव लक्षणम् अङ्गीकरणीयम्। अनधिगत अर्थगन्त्रप्रमाणम् इति लक्षणं न इति एतावता उक्तम्। अग्रे सः
अग्रिमं विषयं स्वीकरोति। प्रमाकरणं प्रमाणम् इति करणम् इति स्वीकृतम्। अत्र तत् करणं कीदृशम् इति सः कथयति इदानीं। ननु प्रमायाः कारणानि बहूनि सन्ति। प्रमात्र प्रमेयादीनि तान्यपि किं करणानि उत न इति प्रश्नं स्वीकरोति। भवन्तः यथार्थज्ञानं प्रमा इति उक्तवन्तः। तस्याः प्रमायाः कारणानि बहूनि सन्ति। प्रमात्र प्रमेयादीनि तान्यपि किं करणानि उत न इति सः पृच्छति। तत्र उच्यते सत्यपि प्रमातरि प्रमेये च प्रमा अनुत्पत्तेः इन्द्रिय संयोगादौ सति अविलंबेन प्रमाकरणं प्रमाणम् इति पूर्वम् उक्तम्। अनधिगत अर्थगन्त्र प्रमाणम् इति लक्षणं नाङ्गीक्रियते इति उक्तम्। तदनन्तरम् इदानीं सः वदति प्रमायाः कारणानि बहूनि सन्ति। प्रमात्र प्रमेयादि तान्यपि किं करणानि उत न इति सः पृच्छति। सत्यपि प्रमातरि प्रमेये च प्रमा अनुत्पत्तेः इन्द्रिय संयोगादौ सति अविलंबेन प्रमोत्पत्तेः अतः इंद्रिय संयोगातिरेव कारणम् इति सः कथयति। अत्र अस्माभिः केचन अन्ये विषयाः ज्ञातव्याः। प्रमा इति अस्माभिः ज्ञातमेव अस्ति। प्रमा इत्यस्य अर्थः अस्माभिः ज्ञातः, यथार्थज्ञानम् इति। अत्र इतोपि पदद्वयं तेन प्रयुक्तम्, प्रमात्र प्रमेयादीनि इति। यः प्रमात्मकं ज्ञानं प्राप्नोति सः प्रमाता भवति। यद् ज्ञानं तेन प्राप्यते प्रमेयं भवति। इदानीं सः वदति प्रमायाः कारणानि बहूनि सन्ति, प्रमाता प्रमेयम् इत्यादि। तान्यपि किं करणानि? भवद्भिः किमुक्तम् आरम्भे? प्रमाकरणं प्रमाणम् इति। करणं नाम साधकतमं करणम् इति। एतानि सर्वाणि प्रमातर प्रमेयादीनि करणानि वा इति सः प्रश्नं स्वीकरोति। यतः तस्य सः किमर्थं तथा प्रश्नः इत्यपि वदति। सत्यपि प्रमातरि प्रमाता भवति, प्रमेयमपि कदाचित् भवति, तथापि प्रमा अनुत्पत्तेः यथार्थज्ञानं न उत्पद्यते। किमर्थं न उत्पद्यते? इन्द्रिय संयोगादौ सति प्रमातरि सति प्रमेये सति प्रमा नोत्पद्यते। किन्तु यदा इंद्रिय संयोगः भवति, इंद्रिय संयोगादौ सति अविलंबेन प्रमोत्पत्तेः। प्रमाता अस्ति, प्रमेयमपि अस्ति, तथापि प्रमा नोत्पन्न। किन्तु यदा इंद्रिय संयोगः भवति अनुक्षणमेव अविलंबेनैव प्रमा उत्पद्यते। तर्हि किं करणम् इति स्वीकरणीयम्? इंद्रिय संयोगादिरेव करणम्। अतः प्रमाता वा प्रमेयं वा करणं नास्ति, इंद्रिय संयोगादिः एव करणम्। तदेव सः स्पष्टीकरोति। प्रमायाः साधकत्व विशेषेपि अनेनैव उत्कर्षेण अस्य प्रमात्रादिभ्योऽपि अतिशयितत्वात् अतिशयितं साधकं साधकतमं तदेव करणम् इति उच्यते। आरम्भे यत्तेन लक्षणम् उक्तमासीत् साधकतमं करणम् इति, तदेव सः अत्र स्पष्टीकरोति। प्रमायाः साधकत्व विशेषेपि
प्रमा मुख्या अस्ति इति वयं जानीमः। तेनैव अनेनैव उत्कर्षेण अस्य प्रमात्रादिभ्योऽपि अतिशयितत्वात् इन्द्रियसंयोगः यः अस्ति सः प्रमातृ इत्याद्यपेक्षयापि अतिशयितत्वात् श्रेष्ठत्वात् अतिशयितं साधकं साधकतमम् साधकतमं करणम् इति लक्षणम् उक्तम्। केवलं साधकं करणम् इति लक्षणं नोक्तमासीत् पूर्वम्। साधकतमम् इत्यस्य अतिशयितम् इति अर्थः उक्तः आसीत्। तदेव करणम् इति उक्तमासीत्। अत्रापि प्रमातृ प्रमेय इत्याद्यपेक्षया इन्द्रियसंयोगः एव अतिशयितः अस्ति इत्यतः तदेव साधकतमम्। किमर्थं तथा उच्यते? प्रमातरि सति अपि प्रमेये सत्यपि प्रमा तु नोत्पद्यते। यदा इन्द्रियसंयोगः भवति अनुक्षणं प्रमा उत्पद्यते। तर्हि किं करणम् इति स्वीकरणीयम्? इन्द्रियसंयोगः एव करणम् इति स्वीक्रियते। तदनन्तरं तस्य आरम्भे यदुक्तमासीत् प्रमाणम् इति उक्त्वा प्रमाणस्य लक्षणम् उक्तमासीत्। प्रमाकरणं प्रमाणम् इति। प्रमाणानि कानि इति एतावता न उक्तमेव, इदानीं वदति। एतावत्पर्यन्तं किं कः विषयः प्रस्तुतः? प्रमाकरणं नाम किं? प्रमा नाम का? यथार्थज्ञानं प्रमा। करणं नाम साधकतमम्। करणम् इति उक्तम् इत्यतः कारणं त्रिविधम् इति उक्तम्। इति अन्ते प्रमाकरणं प्रमाणम् इति प्रमाणस्य लक्षणम् एतावता उक्तम्। प्रमाणं नाम किं? कानि प्रमाणानि इति इदानीं वदति। तानि प्रमाणानि चत्वारि। तथा च न्यायसूत्रम्। चत्वारि प्रमाणानि प्रत्यक्षम्, अनुमानम्, उपमानं, शब्दः इति चत्वारि प्रमाणानि। न्यायसूत्रं दर्शयति प्रत्यक्षानुमान उपमान शब्दाः प्रमाणानि इति। न्यायसूत्रेषु प्रथमाध्यायस्य प्रथमे पादे तृतीयं सूत्रम्। प्रत्यक्षानुमानोपमान शब्दाः प्रमाणानि इति। चत्वारि प्रमाणानि भवन्ति। प्रत्यक्षम्, अनुमानम्, उपमानं, शब्दः इति। इदानीम् एकैकमपि प्रमाणं विशेषेण सः प्रस्तौति। आरम्भे प्रत्यक्षम् इति स्वीकरोति। प्रत्यक्षसम्बद्धान् सर्वान् विषयान् उक्त्वा अनन्तरम् अनुमानं स्वीकरोति। अनन्तरम् उपमानं स्वीकरोति। शब्दं स्वीकरोति। प्रत्यक्षं नाम यद् दृश्यते सामान्यतः तदेव प्रत्यक्षम् इति प्रसिद्धं वयं जानीमः। अनुमानं तु न्यायशास्त्रे अत्यन्तं प्रसिद्धं। पर्वतो वह्निमान् धूमात् इति सर्वेपि नैयायिकाः उदाहरणत्वेन स्वीकुर्वन्ति। तादृशम् अनुमानम् इति उच्यते। उपमानं सादृश्यज्ञानम् उपमानम् इति स्वीक्रियते। शब्दः आप्तवाक्यं शब्दः इति सामान्यतः अर्थः उक्तः। एकैकमपि विषयं सः स्वयमेव ग्रन्थकारः विशिष्य वदति। अग्रे एकैकशः विषयं पश्यामः। प्रत्यक्षम् इति उक्तम्। प्रत्यक्षम् इति पदस्य अर्थं तु वयं जानीमः एव। अक्षिणी नेत्रम् अक्षि इत्युच्यते। प्रति अक्षम् नेत्रयोः पुरतः यद् दृश्यते तदेव प्रत्यक्षम् इति लौकिकः अर्थः वक्तुं शक्यते। किन्तु शास्त्रीयः अर्थः कः भवति? किं पुनः प्रत्यक्षम्? साक्षात्कारि प्रमाकरणं प्रत्यक्षम्। साक्षात्कारि साक्षात्करोति यत् प्रमाकरणं तदेव प्रत्यक्षम्। किं तत्? सः विवरणं करोति। साक्षात्कारिणी च प्रमा सा एव उच्यते या इन्द्रियजा। इन्द्रियेण उत्पन्ना या प्रमा सा साक्षात्कारिणी प्रमा इति उच्यते।
वयं प्रत्यक्षज्ञानम् इति यद् वदामः, इन्द्रियैः अस्माभिः प्रत्यक्षज्ञानं प्राप्यते। अत्र प्रत्यक्षम् इत्यनेन केवलं नेत्राभ्याम् इत्येव अर्थः न। इन्द्रियैः यद्यद् ज्ञानं प्राप्यते, त्वगिन्द्रियेण वा श्रोत्रेन्द्रियेण वा चक्षुरिन्द्रियेण वा यद्यद् इन्द्रियजन्यं यद्यद् ज्ञानं भवति, इन्द्रियजा प्रमा साक्षात्कारिणी तत्सर्वमपि प्रत्यक्षम् इति उच्यते। प्रत्यक्षं द्विविधम् इति सः कथयति। सा द्विधा सविकल्पक निर्विकल्पक भेदात्। एतत् सर्वमपि एकैकशः सः अग्रे स्पष्टीकरोत्येव, तदा एव तत् पश्यामः सविकल्पकं नाम किं, निर्विकल्पकं नाम किम् इति। आहत्य अत्र प्रत्यक्ष प्रमा द्विधा इति सः उक्तवान्, सविकल्पकं निर्विकल्पकम् इति। तादृश सविकल्पक निर्विकल्पक ज्ञानं यद्भवति अथवा प्रत्यक्ष प्रमाया भवति, तस्याः करणं त्रिविधं। कदाचित् इन्द्रियं, कदाचित् इन्द्रिय अर्थसन्निकर्षः, कदाचित् ज्ञानम्। अत्र इन्द्रिय अर्थसन्निकर्षः इत्यस्ति। अर्थः नाम यद्वयं पुरतः पश्यामः ये पदार्थाः भवन्ति, सन्निकर्षः नाम सम्बन्धः, इन्द्रिय अर्थसन्निकर्षः। यं कमपि पदार्थं यदा वयं पश्यामः, अस्माकम् इन्द्रियेण सह तस्य पदार्थस्य सम्बन्धः उत्पद्यते, तदा तं पदार्थं वयं जानीमः। तत् कथं भवति इति अग्रे स्पष्टीभवति। एवञ्च करणं त्रिविधं। प्रमायाः, प्रत्यक्षप्रमायाः करणं त्रिविधं। कदाचित् इन्द्रियं, कदाचित् इन्द्रियार्थसन्निकर्षः, कदाचित् ज्ञानम्। ज्ञानं कथम् उत्पद्यते इति ज्ञानस्य प्रक्रियां सः अत्र वदति। कदा पुनः इन्द्रियं करणं? यदा निर्विकल्पकरूपा प्रमा फलं, तदा इन्द्रियं करणम् इति सः कथयति। यत्र भवद्भिः उक्तं कदाचित् इन्द्रियं, कदाचित् इन्द्रियार्थसन्निकर्षः, कदाचित् ज्ञानम् इति, एतत् त्रिविधं करणम् उक्तम्। एकैकमपि पृथक् इदानीं सः विवृणोति। कदाचित् इन्द्रियम् इति उक्तं। कदा इन्द्रियम् इति सः तस्य उत्तरं वदति। कदा पुनरिन्द्रियं करणं? यदा निर्विकल्पकरूपा प्रमा फलं, तदा इन्द्रियं करणं। तत्र ज्ञानं कथम् उत्पद्यते इति सः विवरणं करोति। तथा हि आत्मा मनसा संयुज्यते, मन इन्द्रियेण, इन्द्रियमर्थेन, इन्द्रियाणां वस्तुप्राप्यकारित्वात्। ततः अर्थसन्निकृष्टेन इन्द्रियेण निर्विकल्पकं नाम जात्यादियोजनाहीनं किञ्चिदिदमिति ज्ञानं जायते। तस्य ज्ञानस्य इन्द्रियं करणं छिदाया इव परशुः। इन्द्रियार्थसन्निकर्षः अवान्तरव्यापारः। छिदाकरणस्य परशोरिव दारुसंयोगः। निर्विकल्पकं ज्ञानं फलं, परशोरिव छिदा। अत्र निर्विकल्पकं ज्ञानं कीदृशमिति तद्वाक्यमत्र नास्ति। पुरतः किमपि वस्तु यदा वयं पश्यामः, एतत् किञ्चन वस्तु इति यत् ज्ञानं प्राप्यते, तद् निर्विकल्पकज्ञानम् इति वक्तुं शक्नुमः। नाम सामान्यतः यत् ज्ञानं भवति, पुरतः कश्चन वृक्षः अस्ति इति स्वीकुर्मः। वृक्षं दृष्ट्वा दूरतः अयं कश्चन पदार्थः इति सामान्यतः यत् ज्ञानं भवति, तद् निर्विकल्पकम्। एतत् किञ्चन अत्र अस्ति इति ज्ञानं यत् भवति, तद् निर्विकल्पकम्।
तमेव दृष्ट्वा अयं वृक्षः इति यदा ज्ञानं जायते तत् सविकल्पकं ज्ञानम् इति विभागः अस्ति। तत् अग्रेपि पुनः स्पष्टी भविष्यति। तादृशं ज्ञानं कथं प्राप्यते निर्विकल्पकरूपं ज्ञानम् इति सः वदति। यदा निर्विकल्पकरूपा प्रमा फलं तदा इन्द्रियं करणम्। निर्विकल्पकरूपं रूपा प्रमा यदा फलं भवति, अस्माभिः उद्दिष्टं फलं निर्विकल्पकरूपा प्रमा अस्माभिः प्राप्तव्या, तादृशं फलं यदा अस्माकम् उद्दिष्टं भवति तदा इन्द्रियं करणम्। तर्हि ज्ञानं कथम् उत्पद्यते इति चेत् तेषां प्रक्रियां ते कथयन्ति। आत्मा मनसा संयुज्यते, आत्मनः मनसः संयोगः भवति, ततः मनः इन्द्रियेण संयुज्यते, मनसः इन्द्रियस्य संयोगः भवति। इन्द्रियम् अर्थेन, इन्द्रियैः वयं पुरतः विद्यमानान् पदार्थान् पश्यामः, इन्द्रियस्य अर्थेन सह संयोगः भवति। अत्र संयुज्यते इति सर्वत्र अन्वयः। आत्मा मनसा संयुज्यते, मनः इन्द्रियेण संयुज्यते, इन्द्रियम् अर्थेन संयुज्यते इति स्वीकरणीयम्। इन्द्रियम् अर्थेन संयुज्यते, इन्द्रियाणां वस्तुप्राप्यकारित्वात्। इन्द्रियेणैव वयं वस्तूनां प्राप्तिं नाम ज्ञानं प्राप्नुमः। इन्द्रियाणां वस्तुप्राप्यकारित्वात्, वस्तुप्रापणम् इन्द्रियैरेव क्रियते। ततः अर्थसन्निकृष्टेन इन्द्रियेण, सन्निकृष्ट इत्यस्य संयुक्त अथवा सम्बन्धयुक्त इत्यर्थः। अर्थसन्निकृष्टेन, अर्थः नाम पुरोवर्ती यः पदार्थः सः अर्थः इत्युच्यते। अर्थसन्निकृष्टेन इन्द्रियेण निर्विकल्पकं ज्ञानम् उत्पद्यते। निर्विकल्पकं नाम किम्? अत्र तेन स्पष्टम् उक्तम्। किञ्चिदिदम् एतत् किञ्चित् इति ज्ञानं। तस्मिन् ज्ञाने तद् ज्ञानं कीदृशं? नाम जात्यादि योजनाहीनं। तस्य नाम नास्ति, जातिः नास्ति, किमपि नास्ति तत्र। किञ्चिदिदम् एतत् किञ्चित् इति यद् ज्ञानं तस्य नाम निर्विकल्पकं ज्ञानम् इति उच्यते। अतः ज्ञानोत्पत्तिः कथं भवति? आत्मा मनसा संयुज्यते, मनः इन्द्रियेण संयुज्यते, इन्द्रियम् अर्थेन संयुज्यते, ततः ज्ञानम् उत्पद्यते। तद् ज्ञानं कीदृशम्? अर्थसन्निकृष्टेन इन्द्रियेण ज्ञानम् उत्पद्यते, निर्विकल्पकं ज्ञानम्। किञ्चिदिदम् इति ज्ञानस्य आकारः, ज्ञानस्य आकारः इति उच्यते। किञ्चिदिदम्, अयं घटः इत्यपि सः ज्ञानस्य कश्चन आकारः इति उच्यते। अत्र निर्विकल्पकज्ञानस्य आकारः किञ्चिदिदम् इति। तत् कीदृशं? नाम जात्यादि योजनाहीनम्। उदाहरणं सः इतोपि स्पष्टीकरोति। तस्य ज्ञानस्य इन्द्रियं करणम्। एतादृश निर्विकल्पकज्ञानस्य करणं किं जातम्? इन्द्रियं जातम्। यतः इन्द्रियाणां वस्तुप्राप्यकारित्वात्। छिदाया इव परशुः। वयं वृक्षच्छेदनं कुर्मः, परशुना वृक्षच्छेदनं कुर्मः। छिदा छेदनक्रिया परशुना क्रियते। अत्र सः विवरणं ददाति। इन्द्रियार्थसन्निकर्षः अवान्तरव्यापारः। इन्द्रियार्थसन्निकर्षः यः अस्ति, इन्द्रियस्य अर्थेन सह सन्निकर्षः सम्बन्धः यः अस्ति, सः अवान्तरव्यापारः। व्यापारः इत्यस्य क्रिया इत्यर्थः। अवान्तरव्यापारः, मध्ये जायमाना क्रिया। कथम् अवगन्तव्यम्? अत्र छिदाकरणस्य परशोरिव दारुसंयोगः। वयं यदा वृक्षं कर्तयामः, आदौ परशुना छेदनं कुर्मः। आदौ किं भवति? परशोः दारुसंयोगः भवति।
दारुसंयोग अनन्तरं वृक्षस्य छेदनं भवति। अतः तत्र मध्ये क्रिया प्रथमं वयं परशुं हस्तेन गृहीत्वा तत्र दारुसंयोगः प्रथमं भवति परशोः, तदनन्तरं छिदा जायते। तर्हि मध्ये का क्रिया जाता? दारुसंयोगः इति अवान्तरव्यापारः। छिदाकरणस्य परशोरिव दारुसंयोगः। निर्विकल्पकं ज्ञानं कीदृशं? निर्विकल्पकं ज्ञानं फलम्। अत्र किञ्चिदिदमिति निर्विकल्पकं ज्ञानं फलम्। कीदृशं तद्? परशोरिव छिदा। यदा परशोः दारुसंयोगः भवति, अनन्तरं यः छेदः भवति, सः तदेव फलं भवति। यथा छिदाकरणे आदौ परशोः दारुसंयोगः भवति, ततः छिदा उत्पद्यते, तथैव अत्रापि इन्द्रियार्थसन्निकर्षः अवान्तरव्यापारः, पूर्वतनः व्यापारः। तेन उत्पद्यमानं ज्ञानं किं? निर्विकल्पकं ज्ञानं, तदेव फलम् इति। एतादृशस्थले इन्द्रियं करणं भवति। यथा तेन पूर्वम् उक्तम्, इन्द्रियं करणम्, इन्द्रियार्थसन्निकर्षः करणं, ज्ञानं करणम् इति। कदा पुनः इन्द्रियार्थसन्निकर्षः करणम् इति सः पृच्छति। तदा सः उत्तरं वदति, यदा निर्विकल्पकज्ञानानन्तरं सविकल्पकं नाम जात्यादियोजनात्मकम् उत्पद्यते, तदा इन्द्रियार्थसन्निकर्षः करणम्। निर्विकल्पकज्ञानं यदा उत्पन्नं, तदनन्तरं सविकल्पकं ज्ञानम् उत्पद्यते। तत् कीदृशं सविकल्पकं ज्ञानं? नाम जात्यादियोजनात्मकम्। तस्य नाम भवति, जातिः भवति, इत्यादि योजना भवति। दिग्धोऽयं, ब्राह्मणोऽयं, श्यामोऽयम् इति विशेषणविशेष्य अवगाहि ज्ञानम् उत्पद्यते। अत्र कश्चन पुस्तके दोषः अस्ति, ब्राह्मणोऽयम् इति भवेत्। दिग्धोऽयं, ब्राह्मणोऽयं, श्यामोऽयम् इति न्यायस्य प्रसिद्धानि उदाहरणानि न्यायशास्त्रे। दिग्धः इति अत्र सामान्यलौकिकव्यवहारे आङ्ग्लभाषादिषु एक्स् इति उच्यते, कश्चन इति वक्तुं। प्राचीनसंस्कृतव्यवहारे दिग्धः इति तस्यैव व्यवहारः आसीत्। अयं दिग्धः, अयं कश्चित् इति अर्थः। ब्राह्मणः, अयं ब्राह्मणः, अयं श्यामः इति। एतत् ज्ञानं कीदृशं? नाम जात्यादि योजनात्मकं। तत्र नाम अस्ति, तत्र जातिरस्ति। श्यामः इत्युक्तं, श्यामत्व जातिः अस्ति इत्येवम्। एतादृशं यज्ञानं दिग्धोऽयं, ब्राह्मणोऽयं, श्यामोऽयम् इति, एतत् सविकल्पकं ज्ञानम् इति उत्पद्यते। तर्हि सविकल्पकज्ञानोत्पत्तेः पूर्वं निर्विकल्पकज्ञानमपि आसीत्। यदा निर्विकल्पकज्ञान अनन्तरं सविकल्पकज्ञानम् इति सः वदति, नाम पूर्वं निर्विकल्पकज्ञानं, ततः सविकल्पकं ज्ञानम् उत्पन्नं। तर्हि पूर्वं किमासीत्? निर्विकल्पकमेव आसीत्। तदा सः वदति, निर्विकल्पकमेव अवान्तरव्यापारः। पूर्वं निर्विकल्पकं ज्ञानमासीत्, सः अवान्तरव्यापारः, अवान्तरक्रिया। ततः सविकल्पकं ज्ञानम् उत्पन्नं, तस्य इन्द्रियार्थसन्निकर्षः करणं, सविकल्पकज्ञानं फलम् इत्येवं सः इन्द्रियार्थसन्निकर्षस्य उदाहरणम् अत्र उक्तवान्।
पूर्वं तेन किमुक्तं प्रमायाः करणं त्रिविधं कदाचित् इन्द्रियं करणं कदाचित् इन्द्रियार्थसन्निकर्षः करणं कदाचित् ज्ञानं करणम् इति इन्द्रियं कदा करणम् इत्यस्य उत्तरम् उक्तवान् निर्विकल्पकज्ञानस्य यदा निर्विकल्पकज्ञानं यदा भवति तदा इन्द्रियं करणं सविकल्पकज्ञानं यदा भवति तदा इन्द्रिय अर्थसन्निकर्षः करणं तदेव एतावता उक्तम्। तादृशे सविकल्पकज्ञाने निर्विकल्पकं ज्ञानमेव अवान्तरव्यापारः। सविकल्पकं ज्ञान फलम् सविकल्पकं ज्ञानं यद् उत्पन्नं तदेव फलम्। तदनन्तरं सः पुनः पृच्छति कदा पुनः ज्ञानं करणम् उत्तरं वदति यदा उक्त सविकल्पकज्ञानानन्तरं हान उपादान उपेक्षा बुद्धयः जायन्ते तदा निर्विकल्पकं ज्ञानं करणं सविकल्पकं ज्ञानम् अवान्तरव्यापारः हानादि बुद्धयः फलम्। तृतीयं सः वदति इदानीं ज्ञानं करणं कदा भवति यदा उक्त सविकल्पकज्ञान अनन्तरं सविकल्पकज्ञानमपि उक्तं सविकल्पकज्ञानम् उत्पन्नं तदनन्तरं हान उपादान उपेक्षा बुद्धयः जायन्ते। हानं नाम त्यागः उपादानं नाम स्वीकरणं तादृश बुद्धयः उपेक्षा बुद्धयः जायन्ते तदा किं करणं भवति निर्विकल्पकं ज्ञानं करणं सविकल्पकज्ञानम् अवान्तरव्यापारः। यतः सविकल्पकज्ञानम् उत्पन्नं तदनन्तरं सः किं चिन्तयति एतत् ज्ञानं स्वीकरणीयं वा त्यक्तव्यं वा इत्यादि बुद्धिः तस्य भवति हान उपादान बुद्धिः भवति। तदा ज्ञानं करणं भवति यदा उक्त सविकल्पकज्ञानानन्तरं हान उपादान उपेक्षा बुद्धयः जायन्ते तदा निर्विकल्पकं ज्ञानं करणं सविकल्पकज्ञानम् अवान्तरव्यापारः। तर्हि फलं किं हानादि बुद्धयः फलं हा एतत् त्यक्तव्यम् एतत् स्वीकरणीयम् इति या बुद्धिः भवति हानादि बुद्धिः हान उपादान बुद्धिः तदेव फलं हानादि बुद्धयः फलम्। इति त्रिविधं तेन उक्तम्। प्रमायाः करणं त्रिविधं कदाचित् इन्द्रियम् इन्द्रियार्थसन्निकर्षः ज्ञानम् इति त्रिविधं प्रमायाः करणम् उक्तम्। एतावत्पर्यन्तम् उक्तेषु विषयेषु यदि कस्यापि सन्देहः अस्ति प्रष्टुमर्हन्ति। सन्देहाः न सन्ति इति मत्वा अग्रे गच्छामः। तत्र निर्विकल्पकम् इत्यस्य उदाहरणम् उक्तमस्ति किञ्चिदिदम् इति। तत्र नाम जात्यादि योजनाहीनम् इत्येव स्पष्टम् उक्तम्। नाम तत्र जातिर्वा नाम वा किमपि न भवति तादृशमेव निर्विकल्पकं ज्ञानम्। अतः सामान्य ज्ञानं निर्विकल्पकं न भवति। जातिः सामान्यमिति पर्यायपदमेव। अत्र कश्चिदाह पूर्वपक्षी पुनः अत्र आक्षेपं करोति। अत्र कश्चिदाह सविकल्पकादीनामपि
इन्द्रियमेव करणम्। भवद्भिः पूर्वम् एतावता किमुक्तम्? निर्विकल्पकस्य इन्द्रियं करणम्, सविकल्पकस्य इन्द्रियार्थसन्निकर्षः करणम् इति द्विधा विभागः कृतः। अत्र पूर्वपक्षी पृच्छति, सविकल्पकादीनामपि इन्द्रियमेव करणं खलु इति तस्य प्रश्नः। भवद्भिः निर्विकल्पकस्य इन्द्रियं करणम् इत्युक्तं, सविकल्पकस्य इन्द्रियार्थसन्निकर्षः इति पर्यन्तं गतं। सः पृच्छति, सविकल्पकस्यापि इन्द्रियमेव करणं खलु, यावन्ति तु अन्तरालिकानि सन्निकर्षादीनि तानि सर्वाणि अवान्तरव्यापारे एव। भवद्भिः किमुक्तम्? अवान्तरव्यापाराः भवन्ति सविकल्पकस्य विषये यदा व्याख्यातं, निर्विकल्पकम् अवान्तरव्यापारः, सविकल्पकं ज्ञानं फलम् इति उक्तं। किन्तु सविकल्पकज्ञानस्यापि इन्द्रियमेव करणं खलु, सन्निकर्षादीनि भवन्ति भवद्भिः व्याख्यातानि, आत्मा मनसा इति सन्निकर्षाः सर्वे भवन्ति, तानि सर्वाणि अवान्तरव्यापाराः एव, आन्तरालिकानि मध्ये विद्यमानानि अवान्तरव्यापाराः एव। अतः सविकल्पकज्ञानस्यापि इन्द्रियमेव करणम् इति अङ्गीकरणीयं खलु इति सः पृच्छति। अत्र पूर्वपक्षिणः एषः आशयः। भवद्भिः उक्तं निर्विकल्पकज्ञानस्य करणम् इन्द्रियम् इति, सविकल्पकज्ञानस्य करणम् इन्द्रियार्थसन्निकर्षः इति। पूर्वपक्षी एवम् आशयं वहति, सविकल्पकस्यापि इन्द्रियं करणं खलु, सन्निकर्षादीनि यानि सन्ति ते सर्वे अवान्तरव्यापाराः भवितुमर्हन्ति इति तस्य आक्षेपः। तस्य उत्तरं विस्तृतरूपेण अग्रे सः वदति। सन्निकर्षाः षड्विधाः सन्ति, संयोगः, संयुक्तसमवायः इति विस्तरतः अग्रे वक्ष्यति। अतः अत्र सः उत्तरं न आरब्धवान् इतोपि। अग्रिमे 5 पुटानाम् अनन्तरं तस्य उत्तरं सः वदति। इन्द्रियार्थयोस्तु यः सन्निकर्षः साक्षात्कारे प्रमाहेतुः सः षड्विध एव इति तस्य उत्तरं सः कथयति अग्रे। अस्य पूर्वपक्षिणः प्रश्नः कः आसीत्? अन्तरालिकानि मध्ये विद्यमानानि सन्निकर्षादीनि यानि सन्ति ते अवान्तरव्यापाराः एव, सविकल्पकस्यापि इन्द्रियमेव करणं खलु इति पूर्वपक्षी पृच्छति। तदा अग्रे सिद्धान्ती वदिष्यति, सन्निकर्षादीनि अवान्तरव्यापाराः अत्र अङ्गीकर्तुं न शक्यन्ते, सविकल्पकादीनाम् इन्द्रियं करणं न भवति, निर्विकल्पकस्यैव इन्द्रियं करणं। सन्निकर्षाः ते कीदृशाः? ते सर्वे कतिविधाः सन्निकर्षाः इति सः 5 पुटानाम् अनन्तरं वदिष्यति। अत्र संयोगः, संयुक्तसमवायः, संयुक्तसमवायः इति वदिष्यति। तस्मात् पूर्वम् अत्र अग्रिमे पुटे किञ्चित् कोष्ठकं दत्तमस्ति। अत्र स्पष्टतया अस्माभिः ज्ञायते, ज्ञानं द्विविधं, ज्ञानं बुद्धिः इति अनर्थान्तरं पर्यायपदं, स्मृतिः अनुभवश्च। आरम्भदिनेषु एव एतस्य चर्चा भवति स्म गणेऽपि। स्मृतिः अनुभवश्च। स्मृतिः अपि द्विधा, यथार्था अयथार्था च इति। अनुभवः द्विविधः,
प्रमा अथवा भ्रमः इति। प्रमा नाम यथार्थः, भ्रमः अयथार्थः। प्रमा चतुर्विधा: प्रत्यक्षम्, अनुमानम्, अनुमितिः, उपमितिः, शब्दज्ञानमिति। तस्य कारणमपि चतुर्विधम्: प्रत्यक्षम्, अनुमानम्, उपमानम्, शब्दः इति। प्रत्यक्षं कथम् उत्पद्यते? इन्द्रियेण उत्पद्यते। अनुमितिः व्याप्तिज्ञानेन, अनुमानं सादृश्यज्ञानेन, पदज्ञानेन शब्दः इति सामान्यतः कोष्ठकम् अत्र दत्तमस्ति। अयथार्थज्ञानस्य पुनः यदा प्रथमदिनस्य पाठे एव उक्तमासीत्, संशयः, विपर्ययः, तर्कः इति। एवम् अयथार्थज्ञानं त्रिविधम्। ज्ञानं द्विविधं: स्मृतिः, अनुभवश्च। स्मृतिरपि द्विविधा: यथार्थ, अयथार्थ। अनुभवः द्विविधः: यथार्थ, अयथार्थ अथवा प्रमा, भ्रमः इति पर्यायपदम्। प्रमा चतुर्विधा: प्रत्यक्षम्, अनुमितिः, उपमितिः, शाब्दज्ञानमिति। इति अत्र कोष्ठके विभागः कृतः अस्ति। अत्र पूर्वपक्षी यः आक्षेपं कृतवान् तस्य प्रश्नः यः आसीत्, सन्निकर्षादीनि व्यापार एव खलु इति तस्य प्रश्नः आसीत्। सन्निकर्षः नाम सम्बन्धः। सः सन्निकर्षः कतिविधः इति इदानीं सः वदति। इन्द्रिय अर्थयोस्तु यः सन्निकर्षः साक्षात्कारि प्रमा हेतुः सः षड्विध एव। इन्द्रियेण सह अर्थस्य संयोगः भवति। संयोगः नाम सम्बन्धः भवति। सन्निकर्षः इति तस्य नाम। यः सम्बन्धः भवति, सन्निकर्षः इन्द्रिय अर्थयोः, तेन किम् उत्पद्यते? साक्षात्कारि प्रमा हेतुः। साक्षात् करोति प्रमाज्ञानम् अस्माभिः साक्षात् क्रियते। तादृशस्य प्रमाज्ञानस्य हेतुः कः भवति? इन्द्रिय अर्थयोः सन्निकर्षः। सः सन्निकर्षः कतिविधः? षड्विधः। स षड्विध एव। संयोगः, संयुक्तसमवायः, संयुक्तसमवेतसमवायः, समवायः, समवेतसमवायः, विशेषणविशेष्यभावः इति षड्विधः सन्निकर्षः उक्तः। एतं षड्विधं सन्निकर्षं वयम् अग्रिमकक्षायां पश्यामः। यदि सन्देहाः सन्ति प्रष्टुमर्हन्ति, अन्यथा कक्षाम् उपसंहरामः। नमस्ते महोदय। नमस्ते। अत्र निर्विकल्पकम् इत्यस्य पुनरेकवारं लक्षणं वक्तुं शक्नोति वा? अवश्यम्। इतोपि स्पष्टं नास्ति। अत्र निर्विकल्पकम् इत्यस्य किमपि विशिष्टं ज्ञानं यदा न भवति तदा तद् निर्विकल्पकम् इति। अत्र उक्तं तेन उदाहरणं किञ्चिदिदम् इति। पुरतः किमपि वस्तु दृष्ट्वा तस्य वस्तुरूपेण एव अस्माकं यदा ज्ञानं भवति तद् निर्विकल्पकम्। नाम तस्य नाम किम् इति अस्माकं ज्ञानं न भवति, कीदृशं तद्वस्तु इति ज्ञानं न भवति। किञ्चन उदाहरणम् इति स्वीकुर्मः। वयं यदा मरुभूमौ गच्छामः, दूरे कश्चन वृक्षः वा कश्चित् दृश्यते। बहु धूलिः भवति, वायुः भवति, दूरे किमपि वस्तु दृश्यते। तत् किं वस्तु इति अस्माभिः तदा नावगम्यते। किम् अस्माकं मनसि तदा किं ज्ञानं जायते? किञ्चिदिदम्, एतत् किमपि वस्तु अस्ति दूरे इत्येव ज्ञायते। तादृशं ज्ञानं यद् जायते तस्य नाम निर्विकल्पकम् इति। तत्र तस्मिन् ज्ञाने नाम वा जातिः वा न भवति। नामजात्यादि योजना हीनम्। तादृशं ज्ञानं यद् भवति निर्विकल्पकम्
कीदृशं तद् निर्विकल्पकज्ञानं किञ्चिदिदम् एतत् किञ्चित् एतत् किञ्चन वस्तु इति सामान्यं ज्ञानं यद्भवति वैशिष्ट्यज्ञानरहितं सामान्यज्ञानं तस्य निर्विकल्पकं ज्ञानम् इति नैयायिकाः व्यवहरन्ति। अस्तु, स्पष्टं महोदय, धन्यवादः। धन्यवादः। मङ्गलश्लोकेन समापयामः। बालोऽपि यो न्यायनये प्रवेशम् अल्पेन वाञ्छत्यलसश्रुतेन संक्षिप्य युक्त्यन्विततर्कभाषा प्रकाश्यते तस्य कृते मयेषा। सर्वेभ्यः धन्यवादाः। शुभदिनम्।